ओ- ओ- ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। प्राणान् नमो भगवते पुरुषाय तुभ्यं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। नियुक्तास्तत्र पशवः तत्तदुद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथा शास्त्रप्रचोदिताः। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda's 14th Sarga. We have seen first 30 mantras. We are seeing beautiful description of how the yaga is getting created. And we are seeing how grand it is, what all efforts, who all are engaged, and at what massive level things are getting arranged. So we continue. All the volunteers, please raise hand. Lalita Balasubramanian ji, please start. Number 30. Shamitre tu hayastatra शामित्रे तु हयस्तत्र तथा जलचराश्च ये तथा जलचराश्च ये ऋषिभिः सर्वमेवैतत् ऋषिभिः सर्वमेवैतत् नियुक्तं शास्त्रतस्तदा नियुक्तं शास्त्रतस्तदा शामित्रे तु हयस्तत्र तथा जलश्चराश्च ये ऋषिभिः सर्वमेवैतत् नियुक्तं शास्त्रतस्तदा शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेवैतत् नियुक्तं शास्त्रतस्तदा. The sacrificial horse, as well as the aquatic creatures, turtle, etc., that had been brought there for the act of sacrifice, all these were bound that very moment by the seers or priests according to the scriptural ordinance. पशूनां त्रिशतं तत्र पशूनां त्रिशतं तत्र यूपेषु नियतं तदा
यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्यः राज्ञो दशरथस्य पशूनां दृशतं तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य पशूनां त्रिशतं तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्यः 300 beasts were tied down at that time to the aforesaid pillars. The foremost of the best horses belonging to King Dasharatha too, they say, was tied down there. कौसल्यातौ हयं तत्र कौसल्यात्तौ हयं तत्र परिचर्यसमन्ततः परिचर्यसमन्ततः कृपाणैर्विससारैनम् कृपाणैर्विससारेणम् त्रिभिः परमया मुदा रेभिः परमया मुदा Short. त्रिभिः त्रिभिः परमया मुदा कौसल्यात्तौ हयं तत्र परिचर्यसमन्ततः कृपाणैर्विससारैणम् त्रिभिः परमया मुदा कौसल्यातौ हयं तत्र परिचर्यसमन्ततः कृपाणैर्विससारैनम् त्रिभिः परमया मुदा Consecrating the said horse on all sides by sprinkling it with water and so on, there Kaushalya, as also the other queens, touched it with great joy with 3 swords. पतत्रिणा तदा सार्धम् पतत्रिणा तदा सार्धम् सुस्थितेन च चेतसा सुस्थितेन च सेदसा अवसद्रजनीमेकाम् अवसद्रजनीमेकाम् कौसल्या धर्मकाम्यया कौसल्या धर्मकाम्यया पतत्रिणा तदा सार्धम् सुस्थितेन च चेतसा अवसद्रजनीमेकाम् कौसल्या धर्मकाम्यया तत्रिणा तदा सार्धम् सुस्थितेन च चेतसा अवसद्रजनीमेकाम् कौसल्या धर्मकाम्यया Nay, with intent to acquire religious merit, Kausalya then spent one night with the said horse, swift as Garuda, the king of the winged creation, with a perfectly composed mind. होताध्वर्युस्तदोद्गाता होताध्वर्युस्तथोद्गादा हस्तेन समयोजयन् हस्तेन समयोजयन् महिष्या परिवृत्याथ महिष्या परिवृत्याथ महिष्या परिवृत्याथ वावातामपरान्तथा वातामपरान् तथा होताध्वर्युस्तथोगादा हस्तेन समयोजयन् महिष्या परिवृत्याथ वातामपरं तथा अपरान् तथा होताध्वर्युस्तदोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्याथ वावातामपरान्तथा The 4 archpriests officiating at the sacrifice
who is the Hota, the Advaryu, the Udgata, and the Brahma, then at the close of the night, caused the king's second wife, ordinarily belonging to the Vaishya class and bearing the generic name of Vavata, along with the first wife bearing the class name of Mahisi, as well as the third wife, known by the class name of Parivriti, to be brought into contact with the horse. पतत्रिणस्त्स्य वपाम् पतत्रिणस्तस्य वपान् उद्धृत्य नियतेन्द्रियः उद्धृत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः ऋत्विक् परमसम्पन्नः तपयामास शास्त्रतः श्रपयामास शास्त्रतः पतत्रिणस्तस्य वपाम् वृद्ध्युत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः पतत्रिणस्तस्य वपाम् उद्धृत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः. Taking out the edible part of the tuber known by the name of Ashwagandha or Ashwagandha, the plant Physalis flexuosa, the chief priest, who had duly controlled his senses and possessed great skill in performing sacrificial rites, cooked it according to the scriptural ordinance. धूमगन्धं वपायास्तु धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः जिघ्रति स्म नराधिपः यथा कालं यथा न्यायम् यथा कालं यथा न्यायम् निर्नुदन् पापमात्मनः निर्नुदन् पापमात्मनः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायम् निर्नुदन् पापमात्मनः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायम् निर्नुदन् पापमात्मनः. The king smelt at the proper time, according to the scriptural ordinance, the odor of the steam of the tuber, driving away thereby his sin, standing in the way of his getting a son. अयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् अग्नौ पास्यन्ति विधिवत् not pa अग्नौ प्रास्यन्ति विधिवत् समस्ता षोडशर्त्विजः समस्ता षड्विजः शर्त्विजः समस्ता षोडशर्त्विजः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ता षोडशर्त्विजः षोडश ऋत्विजः. So ऋत्विजा's brahmana षोडश 16. अग्नौ प्रास्यन्ति विधिवत् समस्ता षोडशर्त्विजः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ता षोडशर्त्विजः. All the 16 Brahmana priests taking part in the sacrificial performances in a body cast into the sacrificial fire with due ceremony all the articles worth consigning into the fire as parts
of a horse sacrifice. लक्षशाखासु यज्ञानाम् लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य अश्वमेधस्य यज्ञस्य वैतसो भागयिष्यते वैतसो भागयिष्यते लक्षशाखासु यज्ञानम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भागयिष्यते लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भागयिष्यते. Whereas the offering to be made at other sacrifices is placed on the boughs of a plaksha tree, that to be made at an Ashwamedha sacrifice is required to be placed on mats of cane. त्रयोश्वमेधः सङ्ख्यातः त्रयोः how to spell again please त्रयहोश्वमेधः सङ्ख्यातः त्रयहोश्वमेधसङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य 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 प्रथमं परिकल्पितम् प्रथमं परिकल्पितं त्रयहोश्वमेधः सङ्ख्यातः कल्पसूत्रे again त्रयहोश्वमेधः is not there. Traya is not there. Triya, one word. त्रयहोश्वमेधः सङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम् त्र्यहोश्वमेधः सङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम्. A horse sacrifice has been declared in the Kalpasutras as well as in the Brahmanas as having its 3 days allotted to Savana, the rite of pressing out the Soma juice. Chatushtoma, Jyotishtoma has been mentioned to be the name of the Savana to be performed on the first of these 3 days. Nikhilanje. Ukhyam dvitiyam sankhyatam उक्त्यं द्वितीयं सङ्ख्यातम् अतिरात्रं तथोत्तरम् अतिरात्रं तथोत्तरम् कारितास्तत्र बहवः कारितास्तत्र बहवः विहिताः शास्त्रदर्शनात् विहिताः शास्त्रदर्शनात् उक्त्यं द्वितीयं सङ्ख्यात् उक्त्यं द्वितीयं सङ्ख्यात् Lalita ji, you can mute yourself. Ukhyam dvitiyam. उक्त्यं द्वितीयं सङ्ख्यातम् अतिरात्रं तथोत्तरं Atiratra, Anuswaras Makara, not Umakara, Nakara. Where did I make? Sorry, Atiratran, Atiratram. Atiratran tathottaram. Start from beginning. Ukhyam. Uktyam dvitiyam sankhyatam. Atiratran tathottaram. Karitastatra bahavaha. Vihita shastra darshanat. Very good. Ukhyam dvitiyam sankhyatam atiratran tathottaram karitastatra bahavaha vihita shastra darshana. The second day's Savana has been named as Uktya, while that to be performed the next third day
has been designated as Atiratra. Many other secondary sacrifices too, as enjoined from the Shastrika point of view, were performed by King Dasharatha on that occasion towards the conclusion of the horse sacrifice. Jyotishto Mayushi Chaivam ज्योतिष्ठो मायुषी चैवम् Atiratrau cha nirmitau अतिरात्रौ च निर्मितौ Abhijidvishvajit Chaivam अभिजिद्विश्वजित् चैवम् Aptoryamau Mahakratuhu आप्तोर्यमौ महाक्रतुः आप्तोर्यामौ महाक्रतुः ज्योतिष्ठो मायुषी चैव अतिरात्रौ च निर्मितौ अभिजिद्विश्वजित् चैवम् आप्तोर्यामौ महाक्रतुः Jyotishto Mayushi Chaivam Atiratrau cha nirmitau Abhijidvishvajit Chaivam Aptoryamau Mahakratuhu. Jyotishtoma and Ayushtoma, 2 rounds of Atiratra, Abhijit and Vishwajit, and 2 rounds of Aptoryama. These were the 8 great sacrifices performed on the said occasion. We'll do both together. 43, 44. Prachim hotre dadau raja प्राचीं होत्रे ददौ राजा Disham swakula vardhanaha विशो स्वकुलवर्धनः Disham दिशो स्वकुलवर्धनः Adhvaryave pratichintu Adhvaryave pratichintu अध्वर्यवे प्रतीचीन्तु Brahmane dakshinandisham ब्रह्मणे दक्षिणां दिशम् Udgatre tu tathodicim उद्गात्रे तु तथोदीचीं Kshinesha vinirmita दक्षिणेशा विनिर्मिता Ashvamedhe mahayajne अश्वमेधे महायज्ञे Swayambhuvihite pura स्वयंभूविहिते पुरा प्राचीं होत्रे ददौ राजा दिशौ स्वकुलवर्धनः अध्वर्यवे प्रतीचीन्तु ब्रह्मणो दक्षिणां दिशम् ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा Prachim hotre dadau raja Disham swakulavarddhanaha Adhvaryave pratichintu Brahmane dakshinam disham Udgatre tu tathodicim Dakshinesha vinirmita Ashvamedhe mahayajne Swayambhuvihite pura. At the conclusion of the sacrifice, the emperor, the promoter of his race, gave away as dakshina or sacrificial fee the eastern quarter of the globe to the Hota, the western to the Advaryu, the southern quarter to the Brahma, and the northern to the Udgata. Such is the dakshina prescribed for the great sacrifice of Ashwamedha, which was performed for the first time by Brahma, the self-born creator of the universe. Ratum samapyatu tada क्रतुं समाप्यतु तदा Nyayatah purusharashabhaha न्यायतः पुरुषर्षभः Ritvibhyo hi dadau raja ऋत्विग्भ्यो हि ददौ राजा Dharantankula vardhanaha
धरान्ताङ्कुलवर्धनः क्रतुं समाप्यतु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरान्ताङ्कुलवर्धनः क्रतुं समाप्यतु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरान्ताङ्कुलवर्धनः. Having concluded the great sacrifice according to the scriptural ordinance, the emperor, a jewel among men and the promoter of his race, actually gave away to the priests who officiated at the sacrifice the earth itself, as specified above on the said occasion. एवं दत्त्वा प्रहृष्टो भूत्. तो ending. एवं दत्त्वा प्रहृष्टो भूत् And sh starting. श्रीमान् इक्ष्वाकुनन्दनः श्रीमानिक्ष्वाकुनन्दनः ऋत्विजस्त्वब्रुवन् सर्वे. त्वब्रुवन् वित्वा has to come. ऋत्विजस्त्रभ्रुवन् सर्वे त्वब्रुवन्. ऋत्विजस्त्वभ्रुवन् सर्वे राजानङ्गतकिल्बिषम्. राजानङ्गतकिल्बिषम् एवं दत्त्वा प्रहृष्टो भूत् श्रीमानिक्ष्वाकुनन्दनः ऋत्विजस्त्वब्रुवन् सर्वे राजानङ्गतकिल्बिषम् एवं दत्त्वा प्रहृष्टो भूत् श्रीमान् इक्ष्वाकुनन्दनः ऋत्विजस्त्वब्रुवन् सर्वे राजानङ्गतकिल्बिषम्. Having made the aforesaid gifts, the glorious Dasharatha, a scion of Ikshvaku, felt extremely delighted. All the priests, however, spoke as follows to the sinless king. भवानेव महीं कृत्स्नाम् भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति. एको रक्षितुमर्हति न भूम्या कार्यमस्माकम् न भूम्या कार्यमस्माकम् न हि शक्ता स्म पालने. न हि शक्ता स्म पालने भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति न भूम्या कार्यमस्माकम् न हि शक्त्या स्म पालने भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति न भूम्या कार्यमस्माकम् न हि शक्ता स्म पालने. You alone are able to protect the entire globe. We have nothing to do with the earth, nor are we able to maintain it. रतास्वाध्यायकरणे रता स्वाध्यायकरणे वयं नित्यं हि भूमिप वयं नित्यं हि भूमिप निष्क्रियं किञ्चिदेवेह निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति. प्रयच्छतु भवानिति रता स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति रतास्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति. As we are constantly devoted to the prosecution of the study of the Vedas, O protector of the earth, give you anything whatsoever by way of consideration at this moment. मणिरत्नं सुवर्णं वा मणिरत्नं सुवर्णं वा कामो यद्वा समुद्यतम् कावो यद्वा समुद्यतम् प्रयच्छ नृपश्रेष्ठ तत्प्रयच्छ नृपश्रेष्ठ धरण्यानप्रयोजनम् धरण्यानप्रयोजनम् मणिरत्नं सुवर्णं वा
गावो यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्या न प्रयोजनम् मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्यान प्रयोजनम्. Bestow on us some superb gem, gold or cows or whatever may be available. O jewel among the protectors of men, we have no use for the earth. एवमुक्तो नरपतिः एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः ब्राह्मणैर्वेदपारगैः गवांशतसहस्राणि गवांशतसहस्राणि दशतेभ्यो ददौ नृपः. दशतेभ्यो ददौ नृपः एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः गवांशतसहस्राणि दशतेभ्यो ददौ नृपः एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः गवांशतसहस्राणि दशतेभ्यो ददौ नृपः. Read only first sentence, one sentence. Told thus by the Brahmanas, who were all masters of the Vedas, the king, who acknowledged none other as his own ruler, bestowed on them 10 lakhs of cows, 100 million gold coins, and 4 times as many silver coins, rupees. Radha Krishnanji, 51. Dashakotim suvarnasya दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणम् रजतस्य च दुर्गुणम् ऋत्विजस्तु ततः सर्वे ऋत्विजस्तु ततः सर्वे प्रददुः सहिता वसु प्रददुः सहिता वसु ऋष्यशृङ्गाय मुनये. We'll continue till 58. ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा ततस्ते न्यायतः कृत्वा प्रविभागन् द्विजोत्तमाः प्रविभागन्ति जोत्तमाः सुप्रीतमनसः सर्वे सुप्रीतमनसः सर्वे प्रत्युचुर्मुदिता भृशम्. प्रत्युजुर्मुदिता भृशम् ततः प्रसर्पकेभ्यस्तु ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यम् जाम्बूनदं कोटिसङ्ख्यम् ब्राह्मणेभ्यो ददौ तदा. ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् हस्ताभरणमुत्तमम् कस्मैचिद्याचमानाय कस्मैचित् याचमानाय ददौ राघवनन्दनः. ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः द्विजेषु द्विजवत्सलः प्रणाममकरोत् तेषाम् प्रणाममकरोत् तेषाम् हर्षव्याकुलतेन्द्रियः. हर्षव्याकुलतेन्द्रियः
व्याकुली हर्षव्याकुलितेन्द्रियः हर्षव्याकुलितेन्द्रियः तस्याशिषोऽथ विविधाः प्रोवैड विसर्ग तस्याशिषोऽथ विविधाः ब्राह्मणैः समुदाहृताः ब्राह्मणैः समुदाहृदाः उदारस्य नृवीरस्य उदारस्य नृवीरस्य धरण्यां पतितस्य च धरण्यां पतितस्य च ततः प्रीतमना राजा ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् प्राप्य यज्ञमनुत्तमम् पापापह पापापहं स्वर्नयनम् पापापहं स्वर्णनयनम् दुस्तरं पार्थिवर्षभैः दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गम् तदोब्रवीदृश्यशृङ्गम् राजा दशरथस्तदा राजा दशरथस्तदा दशकोटिं सुवर्णस्य रजतस्य च दुर्गुणम् ऋत्विजस्तु ततः सर्वे प्रददुः सहितावसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायदः कृत्वा प्रविभागन् द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्युजुर्मुदिता भृशम् too long, too short. प्रत्युजुर्मुदिता भृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं समुपाहितः Samahitah. हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ So we'll do a हस्ता trick forward. Daridraya dvijayat yadvija. दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मैचित् याजमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः प्रणाममकरोत्तेषाम् हर्षव्याकुलितेन्द्रियः तस्याशिषेथ विविधाः Shisho, ब्राह्म not shishe, shisho. Ashisha. तस्याशिषोऽथ विविधाः ब्राह्मणैः समुदाहृदाः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापामहं स्वर्णयनं Not दुरस्तम् maham. Papapaha. पापापहं स्वर्णयनं पापामहं Not स्वर्णयनं maham. Not maham. Paham. पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः तदोब्रवीदृश्यशृङ्गम् राजा दशरथस्तथा Very good. Sajivji, you read the meaning and then I will chant because then we'll get an idea because the paragraph is long. If we will understand and then revisit the Sanskrit, probably the meanings will come to us of some words.
Thereupon, all the priests combined handed over the entire wealth to the sage Rishyashringa and the wise Vasishtha for equitable distribution. Having had the whole wealth equitably divided to Rishyashringa and Vasishtha, all those eminent Brahmanas now felt much delighted at heart and said, "We are highly pleased." Fully composed in mind, the king then gave away on that very occasion 10 million gold coins to Brahmanas that had come from outside to witness the sacrifice. When no money was left on hand for distribution, Dasharatha, the delight of Raghu's race, promptly gave away one of his excellent bangles to a certain unknown indigent Brahmana who asked for a gift. The Brahmanas, having been duly propitiated, the king, who was so fond of the Brahmanas and whose senses were all excited through joy, offered salutation to them. On that magnanimous soul, a hero among men, lying prostrate on the ground, benedictions of various kinds were forthwith pronounced in suitable words by the Brahmanas. The king now felt delighted at heart to have succeeded in completing the sacrifice, unsurpassed by any other, capable of dispelling sins that stood in the way of his getting a male progeny and transporting him to heaven, and was hard to carry through even for the foremost of kings. King Dasharatha then said to Rishyashringa on that very occasion, दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणं ऋत्विजस्तु ततः सर्वे प्रददुः सहितावसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्युचुर्मुदिता भृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदङ्कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमं कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः द्विजेषु द्विजवत्सलः प्रणाममकरोत् तेषां हर्षव्याकुलितेन्द्रियः तस्याशिषोऽथ विविधाः ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गं राजा दशरथस्तदा. What did the Raja say? 59. कुलस्य वर्धनं तत्तु कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रत कर्तुमर्हसि सुव्रत तथेति च स राजानम् तथेति च स राजानम् उवाच द्विजसत्तम वित्वा उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् न एण्डिङ्ग् भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वहाः चत्वारस्ते कुलोद्वहाः कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रत तथेति च स राजन् उवाच राजानं द्विजसत्तमः राजन् राजानं तथेति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वहा चत्वारस्ते कुलोद्वहाः गुड् कुलस्य वर्धनं तत्तु
कर्तुमर्हसि सुव्रत तथेति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वहाः. Be pleased, O sage of auspicious vows, to do further that which may tend to promote my race. I shall do accordingly, replied that jewel among the Brahmanas to the king, so that 4 such sons will be born to you, as will propagate your race. ततस्य वाक्यं मधुरं निशम्य सतस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः. प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा जगामहर्षं परमं महात्मा अमृष्य शृङ्गं पुनरप्युवाच. तमृष्य शृङ्गं पुनरप्युवाच ॐ सतस्य तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः. हरिः ओम्. बालकाण्डे 14 सर्गः हरिः ओम्. सतस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयदो नृपेन्द्रः जगामहर्षं परमं महात्मा तमृष्य शृङ्गं पुनरप्युवाच. ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः हरिः ओम्. Very nice. सतस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तमृष्य शृङ्गं पुनरप्युवाच. ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः. हरिः ओम्. That high-souled and piously disposed emperor experienced great joy to hear his sweet assurance, and bowing low to him, reiterated his prayer to the celebrated Rishyashringa. Thus ends Canto 14 in the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. Rama we offer, we enter the next. Shobhaji. Panchadasha Sargaha. In this, Rishyashringa conducts a sacrifice for securing birth of sons to Dasharatha. The gods approach Brahma in that very sacrifice with a prayer for bringing about the death of Ravana. And Brahma implores Lord Vishnu, also present there, to descend in the house of Dasharatha and do away with Ravana. And the Lord undertakes to kill Ravana. Medhavi tu tato dhyatva मेधावी तु ततो ध्यात्वा सकिञ्चिदिदमुत्तरम् स किञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तन्तु लब्धसंज्ञस्ततस्तन्तु वेदज्ञो नृपमब्रवीत्. वेदज्ञो नृपमब्रवीत् मेधावी तु ततो ध्यात्वा स किञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तन्तु वेदज्ञो नृपमब्रवीत्. मेधावी तु ततो ध्यात्वा स किञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तन्तु वेदज्ञो नृपमब्रवीत्. Having deeply pondered a little,
then as to what should be done next, and presently becoming conscious of his surrounding, the highly intelligent Rishyasringa, well versed in the Vedas, spoke to King Dasharatha as follows. इष्टिन्तेऽहं करिष्यामि इष्टिन्तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् पुत्रीयां पुत्रकारणात् अथर्वशिरसि प्रोक्तैः अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः मन्त्रैः सिद्धां विधानतः इष्टिन्तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः इष्टिन्तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः For the sake of securing sons to you, I shall duly perform a sacrifice capable of procuring a male progeny and well known for its unfailing effect with the help of mantras, sacred texts taught in the Atharva Veda. ततः प्राक्रमदिष्टिन्ताम् ततः प्राक्रमदिष्टिन्ताम् पुत्रीयां पुत्रकारणात् पुत्रीयां पुत्रकारणात् जुहावाग्नौ च तेजस्वी जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा मन्त्रदृष्टेन कर्मणा ततः प्राक्रमदिष्टिन्तां पुत्रीयां पुत्रकारणात् जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा ततः प्राक्रमदिष्टिन्ताम् पुत्रीयां पुत्रकारणात् जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा For securing the birth of 4 sons to Dasharatha, the glorious Rishyasringa forthwith commenced the said sacrifice capable of procuring a male progeny and poured oblations into the sacred fire according to the procedure shown in the sacred texts. ततो देवास गन्धर्वाः ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै टु द्वित्वस् भागप्रतिग्रहार्थं वै समवेता यथाविधि समवेता यथाविधि ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै समवेता यथाविधि ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै समवेता यथाविधि The various gods, including Brahma, accompanied by Gandharvas, celestial musicians, Siddhas, a class of semi-divine beings naturally endowed with mystic powers, and the greatest of seers assembled there to accept in person their share of offerings according to the established procedure. तासमेत्य तथा न्यायम् तासमेत्य यथा न्यायम् तस्मिन् सदसि देवताः तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारम् अब्रुवन् लोककर्तारम् ब्रह्माणं वचनं ततः ब्रह्माणं वचनं ततः
तासमेत्य यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्राह्मणौ वचनं ततः Asametya yatha nyayam. Did you say Brahmana? It is Brahmana. Did you say Sorry, Brahmana? I'll just repeat that. I Yeah. did. तासमेत्य यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्रह्माणौ वचनं ततः Asametya yatha nyayam tasmin sadasi devataha abruvallokakartaram brahmanam vachanam tataha. Approaching Brahma, the maker of the universe, in that very assembly, congregated for the sacrifice, according to their respective rank, of course unperceived by mortal men, the aforesaid divinities presently addressed the following prayer to him. Bhagavam svat prasadena भगवंस्त्वत् प्रसादेन Ravano nama rakshasaha रावणो नाम राक्षसः Sarvano badhate viryat. सर्वान्नो बाधते वीर्यात् Ending Virya and then Sha starting. Shasitun tanna shaknumaha. शासितुं तन्न शक्नुमः Hmm. भगवंस्त्वत् प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्यात् शांसितुं तन्न शक्नुमः Viryat. Sarvanaham. Bhagavam svatprasadena Ravano nama rakshasaha Sarvano badhate viryat Shasitun tanna shaknumaha. By dint of the prowess acquired through your grace, O Lord, the ogre named Ravana is molesting us all. We cannot subdue him. Tvaya tasmai varo dattaha त्वया तस्मै वरो दत्तः Pritena bhagavanstada प्रीतेन भगवंस्तदा Manayantascha tannityam मानयन्तश्च तन्नित्यम् सर्वन्तस्य क्षमामहे तस्य क्षमा द्वित्वा सर्वन्तस्य क्षमामहे त्वया तस्मै वरो दत्तः प्रीतेन भगवंस्तदा मानयन्तश्च तन्नित्यम् सर्वन्तस्य क्षमामहे त्वया तस्मै वरो दत्तः प्रीतेन भगवंस्तदा मानयन्तश्च तन्नित्यं सर्वन्तस्य क्षमामहे. A boon was conferred on him by you while he was practicing austerities, O Lord. Pleased as you were with him, and respecting it as we do, we have always brooked all his wrongdoings. उद्वेजयति लोकां स्त्रीन् न एंडिंग. उद्वेजयति लोकां स्त्रीन् Who starting? Uchritan dveshti durmatiः. उच्छ्रितान् द्वेष्टि दुर्मतिः चक्रं त्रिदश राजानम्. शक्रन् त्रिदश राजानम् प्रहर्षयितुमिच्छति. प्रदर्शयितुमिच्छति उद्वेजयति लोकां स्त्रीन् उच्छ्रितान् द्वेष्टि दुर्मतिः
शक्रन्त्रिदश राजानं प्रदर्शयितुमिच्छति उद्वेजयति लोकां स्त्रीन् उच्छ्रितान् द्वेष्टि दुर्मतिः शक्रं त्रिदश राजानं प्रदर्शयितुमिच्छति. The evil-minded fellow is harassing all the three worlds, hates the exalted or prosperous, and seeks to overpower even Indra, the Lord of Paradise. ऋषीन् यक्षान् सुगन्धर्वान्. ऋषीन् यक्षान् सगन्धर्वान्. Did I say Su over there? ऋषीन् यक्षान् सगन्धर्वान्. Okay. ब्राह्मणान् असुरांस्तथा. ब्राह्मणान् असुरांस्तथा. अतिक्रामति दुर्धर्षः. अतिक्रामति दुर्धर्षः. वरदानेन मोहितः. वरदानेन मोहितः. ऋषीन् यक्षान् सगन्धर्वान् ब्राह्मणान् असुरांस्तथा. अतिक्रामति दुर्धर्षः वरदानेन मोहितः. ऋषीन् यक्षान् सगन्धर्वान् ब्राह्मणान् असुरांस्तथा अतिक्रामति दुर्धर्षः वरदानेन मोहितः. Infatuated by the boon conferred by you and hard to subdue, he treats profanely rishis, yakshas, a class of demigods, including Gandharvas, the Brahmanas, and demons. नैनं सूर्यः प्रतपति. नैनं सूर्यः प्रतपति. पार्श्वे वाति न मारुतः. पार्श्वे वाति न मारुतः. चलोर्मिमालीतं दृष्ट्वा. चलोर्मिमालीतं दृष्ट्वा. समुद्रोऽपि न कंपते. समुद्रोऽपि न कंपते. Mark this verse, important verse. नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः. चलोर्मिमालीतं दृष्ट्वा समुद्रोऽपि न कंपते. नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः. चलोर्मिमालीतं दृष्ट्वा समुद्रोऽपि न कंपते. The sun does not scorch him in midsummer, the wind does not blow furiously past him. Seeing him, the ocean does not get agitated, though naturally consisting of turbulent waves. Lalita ji, continue. Anmahanno bhayam tasmat. You want to chant? Yes. Chant. Can I try? You had asked me to tell Ramayana, Ram Raksha. Ram Rakshana. So I have practiced it a little bit. Can I tell? Say this. Say, Yes. Yes. Yes, darling. Please say. Shri Ganesha Namaha Asya Shri Ramarksha Stotramantrasya Udakaushikarishihi Shri Sita Ramachandro Devata Anushtupachandaha Sita Shaktihi Shri Madhanumanakilakam Shri Ramachandra Pratyarthe Jape Vinyogaha Atha Dhyanam Dhyahedrajanubahum धृतशनुधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतु मुर्जुटामण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोपलेश्यामं
रामं राजीवलोचनं जानकी लक्ष्मणोपेतं दतामुक्तमण्डितं सासीदूतनिर्बाणं पाणिनक्षचिरान्तकं स्वलीलया जगद्धातु माविर्भूतविजन्निभो रावणरक्षा पठितपत्न्या पावप्नीं सनकानदा शिरो मे राघवपातु बालं दशरथात्मजा कौसल्यो दिशो पातु विश्वामित्रप्रियश्रुति पालं मामुखकत्राता मुखं सौमित्रिवसना. Oh, you have done so much. Bravo. Excellent. Now, next week when you will come, you will memorize next few. So now we have come only Mukham Sammitri. We have to put the kavach on the whole body. Grana is over. Only Mukham has happened. Now all the Skanda will come, Bahu will come. Everything we need to know. We have to put the whole kavach. Okay. One, you should chant little slow so that pronunciation will come correct. Otherwise, you will go wrong in the pronunciation. You're so sweet. Love you so very much. You made my Ramayana class the greatest one by remembering Rama Raksha Stottra. Can you tell me your name again, darling? Nirja. Neeraja. Okay. You are 5 years old. 6. 6. Oh, you've become 6 now. Okay. Okay. So next Sunday we are meeting again. From Mukham, what is the rest of the Kavacham? We need to know that. Okay. Ask grandma the meaning of that. Where are you putting which Kavacham? Rama's name you are chanting and putting Bhalam Dasharathatmajaha. Then all the so which Rama's name is on which part of the body? Different parts of the body names you are telling. And each body part is having Rama's one name. So grandma is going to tell you that before next Sunday. Okay. See you. Love you. Bless you abundantly, my dear. Thank you. Let's start. Number 11. Tanmahanno bhayantasmat तन्महन्नो भयन्तस्मात् rakshasad ghora darshanat राक्षसात् घोरदर्शनात् vadharthantasya bhagavan वधार्थं तस्य भगवन्. no ending and starting is O. Upayam kartumarhasi. उपायं कर्तुमर्हसि. Sandhi class people, can you name the Sandhi now? What happened over here? Bhagavan. Double na came, but one na we omitted. Quickly. What happened? What happened in that Sandhi now? Bhagavan Nupaya. Now one na we omitted. How did that one extra na came? Why did we start with Upaya? Quickly, quickly. Gamudagamasanti. Namudagama Sandhi. Excellent. तन्महन्नो भयन्तस्मात् राक्षसात् घोरदर्शनात् वधार्थं तस्य भगवन् नुपायं कर्तुमर्हसि. Not Nupaya, we just now said. उपायं कर्तुमर्हसि. तन्महन्नो भयन्तस्मात् राक्षसात् घोरदर्शनात् वधार्थं तस्य भगवन् उपायं कर्तुमर्हसि. Therefore, we are very much afraid of that augur of frightful aspect. Be pleased, O Lord, to devise some means of putting an end to him. एवमुक्तः सुरैः सर्वैः एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततो ब्रवीत् चिन्तयित्वा ततो ब्रवीत् हन्तायन् विदितस्तस्य हन्तायं विदितस्तस्य वधोपायो दुरात्मनः वधोपायो दुरात्मनः. एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततो ब्रवीत्. Say that Visarga. एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततो ब्रवीत् हन्तायं विदितस्तस्य वधोपायो दुरात्मनः. एवमुक्तः सुरैः सर्वैः
चिन्तयित्वा ततो ब्रवीत् हन्तायं विदितस्तस्य वधोपायो दुरात्मनः. Pondering a while when prayed to thus by all the gods, Brahma now said, I am glad the means of dispatching that evil-minded fellow has come to my mind. तेन गन्धर्वयक्षाणाम् तेन गन्धर्वयक्षाणाम् देवतानां च रक्षसाम् देवतानां च राक्षसाम् अवध्योऽस्मीति वा गुप्ता अवध्योऽस्मीति वा गुप्ता तथेत्युक्तं च तन्मया. तथेत्युक्तं च तन्मया. तेन गन्धर्वयक्षाणान् देवतानां च रक्षसाम् अवध्योऽस्मीति वा गुप्ता तथेत्युक्तं च तन्मया. तेन गन्धर्वयक्षाणां देवतानां च रक्षसाम् अवध्योऽस्मीति वा गुप्ता तथेत्युक्तं च तन्मया. Let me prove incapable of being killed by the Gandharvas and Yakshas, gods and augurs. This was the prayer addressed by him to me, and so be it were the words uttered by me then. I think now Sajeev ji can take over. Lalita ji, I'll give you a few verses to him because we will not fit in the time for the daily Gita. Na kirtayadavajnanat Nakirtayadavajnanat Tadraksho manushamstada Tadraksho manushamstada Tasmat samanushat vadhyaha Tasmat samanushad vadhyaha Mrityurnanyosya vidyate Mrityurnanyosya vidyate Nakirtayadavajnanat Tadraksho manushamstada Tasmat samanushad vadhyaha Mrityurnanyosya vidyate. Na kirtayadavajnanat tadraksho manushamstada tasmat samanushad vadhyaha mrityurnanyosya vidyate. The said augur did not mention human beings on that occasion out of contempt for them. Therefore, he is doomed to being killed by a human being alone. Otherwise, there is no death for him. Etachratva priyam vakyam. Etachratva priyam vakyam. Shrutva only. There is no ukara, but we should give. Etachratva priyam vakyam. Etachratva priyam vakyam. Brahmana samudahritam. Brahmana samudahritam. Deva maharshayas sarve. Deva maharshayas sarve. Prahishtaste bhavam sada. Prahishtaste bhavam sada. Etachritva priyam vakyam brahmana samudahritam deva maharshayas sarve prahishtaste bhavam sada. Etachritva priyam vakyam brahmana samudahritam deva maharshayas sarve prahishtaste bhavam sada. All the divinities and great rishis mentioned above felt supremely delighted at that moment to hear this happy revelation communicated by Brahma. Etasminnantare Vishnuho Etasminnantare Vishnuhu upayato mahadyutihi Upayato mahadyutihi Shankha chakra gada panihi Shankha chakra gada panihi Itavasa jagatpatihi
पीतवासा जगत्पतिः वैनतेयं समारुह्य वैनतेयं समारुह्य भास्करस्तो यदै यथा भास्करस्तो यदं यथा सप्तहाटककेयूरः तप्तहाटककेयूरः वन्द्यमानः सुरोत्तमैः. वन्द्यमानः सुरोत्तमैः. So Bhagavan has come in this verse. एतस्मिन्नन्तरे विष्णुः उपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः वैनतेयं समारुह्य भास्करस्तो यदं यथा तप्तहाटककेयूरः वन्द्यमानः सुरोत्तमैः. You can read the meaning as well, then I will chant. In the meantime, arrived there, riding on the back of Garuda, the king of birds, as the sun on a cloud, the extremely resplendent Vishnu, the lord of the universe, clad in yellow and wielding a conch, discus, and mace in his hands, nay, decked with a pair of armlets of refined gold, and being glorified by the foremost of gods. Beautiful. We'll keep this image in our mind before we conclude the class, how God has arrived. एतस्मिन्नन्तरे विष्णुः उपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः वैनतेयं समारुह्य भास्करस्तो यदं यथा तप्तकेयूरः वन्द्यमानः सुरोत्तमैः. Shri Ram, with his krupa, we have done 4 verses less than what we have done last time. We have done about 47 verses today. Never mind. We will go with this speed though. We'll complete, at least hit about 51 verses per class. Next week, we still have one more session before we take a June break. Let's end the session to join Daily Gita. Anybody has any doubt in any pronunciation? Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Jai Shri Ram. Hari Om everyone. Thank you for joining. Let's join Daily Gita and meet next Sunday. Hari Om. Hari Om, Asha ji. Thank you. Hari Om you. ji. Thank you. Hari Om. Thank you.